विदिताखिल शास्त्रसुधा जलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिकमे शरणम् करुणावरुणालय पालय मां भवसागरदुःखविदूनहृदम् रजयाखिलदर्शनतत्त्वविदं भवशङ्करदेशिकमे शरणम् भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वर जीवविवेकविदं भवशङ्करदेशिकमे शरणम् भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वालय मोहमहाजलधिं भवशङ्करदेशिकमे शरणम् सुकृते धिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे शरणम् जगतीमवितुं कलिताकृतयो विचरन्ति महामहसच्चलतः अहिमांशुरिवात्रविभासि गुरो भवशङ्करदेशिकमे शरणम् गुरुपुङ्गवपुङ्गवकेतनते समतामयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्त्वनिधे भवशङ्करदेशिकमे शरणम् विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो श्रुतमेव विधेहि कृपां सहजां भवशङ्करदेशिकमे शरणम्